ओम सर्वाबाधविनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ओम सर्वाबाधविनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ओम सर्वाबाधविनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ओम सर्वाबाधविनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मित्रप्रसादेन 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 भविष्यति न संशयः। ओम सर्वाबाधविनिर्मुक्तो धनधान्यसुतान्वितः
धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्रप्रसादेन
भविष्यति न संशयः। ॐ सर्वबाधाविनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन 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 भविष्यति
भविष्यति न संशयः। ॐ सर्वाबाधविनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वाबाधविनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वाबाधविनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वाबाधविनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वाबाधविनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वाबाधविनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वाबाधविनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वाबाधविनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वाबाधविनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वाबाधविनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वाबाधविनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः।